Are in listen-only mode. सर्वेभ्यः नमस्कारः शुद्धिकौमुदी कक्षां प्रति भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतनकक्षायां रूपलिङ्गवचनादिदोषाः इति विषये किञ्चित् दृष्टवन्तः। तस्मिन् अध्याये कांश्चन विषयान् वयम् अवलोकितवन्तः। विशेषेण रूपदोषाः इति विषयः अस्माभिः दृष्टः। तस्य एव अध्यायस्य अग्रिमे भागे वयं लिङ्गदोषाः इति विषयं स्वीकुर्मः अस्यां कक्षायां। संस्कृतभाषायां लिङ्गव्यवस्था अतिविलक्षणा। कः शब्दः किं लिङ्गकः इति ज्ञातुं न शक्यते अल्पेन प्रयासेन। पर्यायपदानि अपि समानलिङ्गकानि न भवन्ति क्वचित्। यथा उदाहरणार्थं शब्दः पुंसि, तस्य स एव अर्थः पदम् इत्यनेनापि लभ्यते। तदर्थकमेव पदं नपुंसके भवति। शब्दः इति पुल्लिङ्गे अस्ति, पदमित्यपि तमेव अर्थं बोधयति, किन्तु तत् नपुंसकलिङ्गम्। तथैव कर्णः पुंसि, शरीरस्य अङ्गं कर्णः पुंसि, तद् तमेव अर्थं बोधयति श्रोत्रं, किन्तु श्रोत्रम् इति नपुंसके। शरीरं नपुंसके, तदर्थकः कायशब्दः पुंसि। कायः शरीरम् इति समानार्थकपदानि, किन्तु शरीरम् इति नपुंसकलिङ्गे अस्ति, कायशब्दः पुंसि अस्ति। एवं संस्कृतभाषायां लिङ्गव्यवस्था अत्यन्तं विलक्षणा। शरीरे विद्यमानाः नासिका, जिह्वा इत्यादयः शब्दाः स्त्रीलिङ्गे सन्ति। उदरं, नेत्रम् इत्येते नपुंसकलिङ्गे सन्ति। एवं लिङ्गव्यवस्था विलक्षणा इति वयं ज्ञातवन्तः। अतः एव पण्डिताः अपि लिङ्गविषये मुह्यन्ति बहुधा, नाम पण्डितानामपि लिङ्गविषये बहुधा सन्देहः भवति। तर्हि लिङ्गज्ञानं कथं वर्धनीयम्? काव्याध्ययनं, कोशपरिशीलनम्, अभियुक्तानां भाषणस्य सश्रद्धं श्रवणम् इत्यादयः अंशाः लिङ्गज्ञानं वर्धयन्ति। ये व्याकरणं पठितवन्तः ते प्रत्ययं दृष्ट्वा लिङ्गम् ऊहन्ते। यथा यदि घञ् प्रत्ययः भवति पुल्लिङ्गं, यदि क्तिन् प्रत्ययः भवति स्त्रीलिङ्गं, यदि ल्युट् प्रत्ययः भवति नपुंसकलिङ्गम् इत्येवं प्रत्ययं दृष्ट्वा लिङ्गम् अभिजानन्ति वैयाकरणः, नाम व्याकरणम् अधीतवन्तः। यत्र प्रत्ययभागः सुस्पष्टः तत्र एतत् ज्ञातुं शक्यते, प्रत्ययद्वारा लिङ्गज्ञानम्। अन्यत्र तु तेषामपि कष्टम् अस्ति एव। वयं लिङ्गविषये कांश्चन अंशान्, कतिचन उदाहरणानि इदानीं पश्यामः। आदौ नियतलिङ्गाः इति विषये किञ्चित् पश्यामः। नियतं लिङ्गं नाम तस्य पदस्य लिङ्गं कदापि न परिवर्तते, तत् नियतलिङ्गम्। केचन नियतलिङ्गाः भवन्ति, विशेष्यनिघ्नानामिव येषां लिङ्गं न परिवर्तते ते उच्यन्ते नियतलिङ्गाः इति। अत्र एकं विशिष्टं पदं प्रयुक्तं, विशेष्यनिघ्नः इति। विशेष्यनिघ्नः इति कश्चन विशिष्टः शब्दः संस्कृतभाषायां भवति, तस्य लिङ्गं कदापि न परिवर्तते। तद्वदेव अत्रापि नियतलिङ्गशब्दाः इति ते उच्यन्ते।
विशेष्यनिघ्नशब्दस्य विशेष्यस्य निघ्नः विशेष्यनिघ्नः विशेष्यस्य अधीनः इति तात्पर्यम्। वयं विशेषणविशेष्यभावविषये वयं जानीमः सुन्दरः बालकः इति, एवं विशेषणविशेष्यभावः अस्ति, तद्विषये विशेष्यनिघ्नः इति पदं प्रयुज्यते। तत्र लिङ्गं विशेष्यस्य लिङ्गम् अनुसृत्य विशेषणस्य लिङ्गं भवति इति वयं जानीमः, सः विशेष्यनिघ्नविषयः। अत्र तु नियतलिङ्गः नाम येषां लिङ्गं न परिवर्तते ते उच्यन्ते नियतलिङ्गाः इति। अत्र केषाञ्चन शब्दानां सङ्ग्रहः कृतः वर्तते। मित्रं, रमेशः मम मित्रम्। अत्र रमेशः इति पुंसि, रमेशः इति पुल्लिङ्गम्, किन्तु मित्रशब्दः नपुंसके अस्ति। मित्रशब्दः पुल्लिङ्गेऽपि अस्ति, किन्तु तस्य अर्थः सूर्यः इति। सुहृत् इति इत्यस्य पर्यायशब्दः यः मित्रशब्दः अस्ति सः तु नपुंसके एव, सः शब्दः पुल्लिङ्गे नास्ति। सुहृत् इत्यर्थं यः बोधयति मित्रम् इति, तस्मिन्नर्थे सः नपुंसके एव, स च नियतलिङ्गः, तस्य लिङ्गपरिवर्तनं न भवति। नियतलिङ्गाः यत्र प्रयुज्यन्ते तत्र यल्लिङ्गं यद्वचनम् इत्यस्य नियमस्य अन्वयः न भवति, अतः तस्य लिङ्गं नियतमेव, मित्रम् इत्येव, सुहृत् इत्यर्थे, मित्रः इति नास्ति। रमेशशब्दः पुंसि चेदपि, रमेशशब्दः पुल्लिङ्गे अस्ति चेदपि, मित्रशब्दः नपुंसके एव भवति, अतः रमेशः मम मित्रः इति न, रमेशः मम मित्रम् इत्येव। आम्, मेदिनीकोशे अस्य अस्य लिङ्गविषये उक्तमस्ति, मित्रं सुहृदि न द्वयोः इति, नाम मित्रशब्दः नपुंसके एव इति उक्तमस्ति मेदिनीकोशे। तथैव वाहनशब्दः अस्ति, वाहनशब्दः अपि नियतलिङ्गः, नपुंसके एव। मयूरः षण्मुखस्य वाहनं, मूषकः गणेशस्य वाहनं, यद्यपि अत्र मयूरः मूषकः इति पुल्लिङ्गे अस्ति शब्दः, शब्दौ पुल्लिङ्गे स्तः, तथापि वाहनशब्दः नियतलिङ्गः, वाहनशब्दः नियतलिङ्गः। मयूरमूषकौ पुंसि स्तः चेदपि वाहनशब्दः नपुंसके एव। वाहन इति विषये, वाहनशब्दविषये कोशः, सर्वं स्याद्वाहनं यानम् इति, अतः वाहनशब्दः नपुंसके, स च नियतलिङ्गः। बन्दी, कारागृहे यस्य बन्धनं भवति, अत्र कश्चन दोषः अस्ति, कारागृहं, कारागृहम् इति भवेत्, कारागृहात् पलायितम् इति, रा इति भवेत्, बन्द्या कारागृहात् पलायितं, कारागृहे यः भवति सः बन्दी अथवा बन्दिः इति उच्यते। अत्र बन्दीशब्दः बन्दिः स्त्रीलिङ्गे, यद्यपि पलायितः कश्चन पुरुषः तथापि तस्य निर्देशाय प्रयुक्तः बन्दीशब्दः स्त्रियाम् एव, अतः बन्द्या पलायितम् इति स्त्रीलिङ्गप्रयोगः एव, एषः अपि नियतलिङ्गः। अस्य शब्दस्य विषये बहुधा भ्रमः भवति, व्यक्तिः इति, रामो नाम कश्चन व्यक्तिः एवम् उक्तवती, अत्र रामः पुमान्, रामशब्दः पुल्लिङ्गे अस्ति, व्यक्तिशब्दः स्त्रीलिङ्गे, व्यक्तिः तु स्त्रियाम्, अतः तद्विशेषणम् अपि स्त्रियां स्यात्, तस्मात् कश्चन इति न, काचन इति प्रयोक्तव्यम्। व्यक्तिः स्त्रियाम् इत्यतः क्रियापदस्थानीयं भूतकृदन्तमपि स्त्रियाम्, अतः उक्तवती इति क्रियापदं स्त्रीलिङ्गे अस्ति। उक्तवती इति पदं यदि न रोचते, लिङ्गभेदरहितम् अवदत् इति लङ् रूपं प्रयोक्तुं शक्यते।
व्यक्तिपदेन अभिधेयः तु पुरुषः एव तथापि व्यक्तिः तु स्त्रियामेव नियतलिङ्गत्वात् एतद् अस्माभिः स्मरणीयम् अभिधेयः अर्थः अन्यलिङ्गकः चेदपि अभिधायकं पदम् अन्यलिङ्गकं भवितुमर्हति संस्कृतभाषायाम् यथा उपरि उदाहरणे वयं पश्यामः रामः इति पुल्लिङ्गे अस्ति चेदपि अन्ते उक्तवती इत्येव तत्र स्त्रीलिङ्गं प्रयुक्तमस्ति तस्य कारणं तु काचन व्यक्तिः इति तस्य अनुगुणं तथा प्रयोगः भवति अभिधेयः अर्थः अन्यलिङ्गः चेदपि अभिधायकं पदम् अन्यलिङ्गकं संस्कृतभाषायां भवितुम् अर्हति एतावत्पर्यन्तं केचन विषयाः लिङ्गविषये उक्ताः अत्र कोऽपि सन्देहः अस्ति चेत् हस्तं कृपया उत्तोलयन्तु नो चेत् अग्रे गच्छामः महादेवन् महोदयस्य प्रश्नः अस्ति वा अस्ति महोदय कृपया पृच्छतु वाहनम् इति शब्दः बहि इति धातोः लुडन्तं भवति किल कस्य धातोः बहि धातोः वाहनं लुडन्तं भवति किल भवति सर्वे लुडन्तशब्दाः नपुंसक नपुंसकलिङ्ग लिङ्गे एव भवति अतः वाहनम् इति विषये कोऽपि विशेषः नास्ति विशेषः नास्ति किन्तु कदाचित् प्रयोगसमये मयूरः इत्युक्तं खलु अतः वाहनः इति भ्रमः मास्तु इति इति तावदेव सुधा महोदयः प्रश्नः अस्ति वा वत्सन् महोदय वत्सन् महोदयस्य प्रश्नः अस्ति मालकोण्डय्य महोदय हरि ओम् नमो नमः नमो नमः कारागृहात् इति अत्र लिखितवान् भवान् सत्यं कारागृहात् इति भवितव्यं पुस्तके कारागारात् इति अस्ति चिन्ता कारागार रा इति दीर्घः भवेत् कारागारात् इति अस्ति द्वयोः समानार्थः एव खलु समानार्थः एव कारागारात् कारागृहात् द्वयोः समानार्थ अस्तु धन्यवादः महोदय मूर्तिमहोदय मूर्तिमहोदयस्य प्रश्नः अस्ति वा नमस्कारः नमस्ते नियतलिङ्गाः सारी ऐ विल् आस्क् इन् इङ्ग्लिश् वेन् दे गेट् यूस्ड् इन् samasas right for example vahana vahanam when it is used as nandi vahanam or garuda vahana then it takes the linga of then it uses then it can lose its niyata lingatva right tatra tu samasa vishe anyah niyamah bhavati samasasya vishe anyani sutrani api santi ते ते शब्दाः तस्मिन् तस्मिन् समासे अन्यत् अन्यत् लिङ्गं रूपं प्राप्नुवन्ति अत्र यदा वाक्ये प्रयुज्यते तदा एते शब्दाः पृथक् शब्दाः नियतलिङ्गाः भवन्ति समासे अन्ये एव नियमाः भवन्ति ओके थैंक यू
सुबोध महोदय नमो नमः नमो नमः अत्र रामो नाम कश्चन व्यक्ति वा रामो नाम काचन व्यक्ति हाँ रामो नाम काचन व्यक्ति ही इत्येव प्रयोक्तव्यम् इति कश्चन इति दोषः ओके सः दोषः इति उपरि उक्तम् वत्सन महोदय वत्सन महोदयस्य प्रश्नः अस्ति वा नमस्ते नमस्ते I don't understand why you say uktavati because vyakti is strilingah satyam atah eva uktavati iti strilinge vaktavyam thank you dhanyawad अग्रिमं विषयं पश्यामः लिङ्गविषये एव केचन सामान्यशब्दाः सन्ति तेषां विषये वयं बहुधा भ्रमं वहामः भ्रमः भवति यथा उदाहरणार्थं सः व्याध्या ग्रस्तः अस्ति वृत्तस्य परिधिः का इति न ज्ञातम् अत्र सन्धिः न कृता तेन काचन ध्वनिः श्रुता जनैः सेतुः निर्मिता इति एतेषु शब्देषु बहुधा अस्माकं लिङ्गविषये प्रमादः भवति अत्र ये शब्दाः प्रयुक्ताः व्याधि परिधि सन्धि ध्वनि सेतवः एते शब्दाः अत्र प्रयुक्ताः ते स्त्रीलिङ्गभ्रमं जनयन्ति अतः एव वाक्येषु स्त्रीलिङ्गभ्रमेण प्रयोगः दृश्यते एतानि सर्वाणि वाक्यानि असाधूनि यतः ते सर्वे शब्दाः पुल्लिङ्गशब्दाः व्याधिना ग्रस्तः परिधिः कः सन्धिः कृतः ध्वनिः श्रुतः सेतुः निर्मितः इति प्रयोगः करणीयः एतेषां शब्दानां पुल्लिङ्गविषये कोशप्रमाणम् अत्र दत्तमस्ति अमरकोशे एते शब्दाः प्रयुक्ताः तत् कोशप्रमाणम् अत्र दर्शितमस्ति स्त्रीरुग्मुजा चोपताप रोगव्याधि गदामयाः परिवेशस्तु परिधिः सन्धिर्ना शब्दे निनाद निनद ध्वनि ध्वान रवस्वनाः सेतुरालौ स्त्रियाम्बुमान् इति एते सर्वे शब्दाः पुल्लिङ्गशब्दाः अतः एतेषां शब्दानां प्रयोगविषये अस्माकम् अवधानं भवेत् अन्ये केचन शब्दाः सन्ति ते शब्दाः उभयलिङ्गाः उभयलिङ्गानां शब्दानां उभयलिङ्गेषु शब्देषु केचन एव शब्दाः अत्र स्वीकृताः सर्वे शब्दाः इति न व्यावहारिकाः केचन शब्दाः अत्र दर्शिताः सन्ति तेन स्वकुटुम्बं कष्टेन पोष्यते स्म कुटुम्बशब्दः पुंसि नपुंसके च इति वदति कोशः अतः उभयतापि प्रयोगः शक्यते प्रसिद्धः शाकशब्दः सः अपि उभयलिङ्गकः गृहिण्या विविधाः शाकाः क्रीताः शाकशब्दः पुंसि नपुंसके च शाकः क्रीतः शाकं क्रीतम् इति उभयथापि प्रयोगः साधुः अस्य कोशप्रामाण्यम् अस्त्री शाकं हारितकम् इति शाकानाम् उदाहरणानि अग्रे दत्तानि सन्ति अस्त्री इत्युक्तं नाम पुल्लिङ्गे नपुंसकलिङ्गे च शाकशब्दः स्त्रीलिङ्गे नास्ति इति कोशे उक्तमस्ति अर्गलम् अर्गला इति स्त्रियां प्रयोगः सः अर्गलाम् अपसार्य द्वारस्य कवाटं
उद्घाटितवान् अर्गला शब्दः अत्र वाक्ये स्त्रीलिंगे प्रयुक्तः सः नपुंसके अपि कोशे अस्य प्रामाण्यमुक्तं तद्विष्कम्भोर्गलं न न इति अर्गला शब्दः स्त्रियामपि नपुंसके अपि अर्गलम् इत्यपि चषकः इति प्रसिद्धः शब्दः चषक शब्दस्य नपुंसके अपि प्रयोगः अस्ति पुल्लिंगे तु प्रसिद्धः चषक शब्दः अस्ति एव सः चषकः उत्तमः अस्ति इति वाक्यं तत्र दर्शितं चषक शब्दः पुंसि नपुंसके च तथा हि कोशः चषको स्त्री पानपात्रम् इति चषकः अस्त्री स्त्रीलिंगे चषक शब्दः नास्ति तस्य अर्थः पुल्लिंगे नपुंसकलिंगे च अस्ति इति अर्थः एषः सभामण्डपः अतिविशालः अस्ति मण्डपशब्दविषये पूर्वमपि उक्तं किञ्चित् मण्डपशब्दः पुंसि नपुंसके च अस्य कोशप्रामाण्यं मण्डपोऽस्त्री जनाश्रयः इति जनाश्रयः इति मण्डप इत्यस्य अर्थः अस्त्री इति उक्तं स्त्रीलिङ्गे नास्ति अयं शब्दः मण्डपशब्दः पुंसि नपुंसके च अग्रिमः शब्दः शकटः इति अयमपि अत्यन्तं प्रसिद्धः शब्दः शकटशब्दः तेन नगरगमनाय शकटः आरूढः इति वाक्यं शकटशब्दः पुंसि नपुंसके च कोशप्रामाण्यं क्लीबेनः शकटोऽस्त्री स्यात् शकटः अस्त्री इति उक्तम् अतः शकटशब्दः पुल्लिङ्गे नपुंसकलिङ्गे च वृक्षे पक्षिभिः नीडः रचितः नीडशब्दः पुल्लिङ्गे नपुंसकलिङ्गे च कुलायो नीडमस्त्रियाम् अस्त्रियाम् इत्युक्तम् अतः नीडशब्दः पुल्लिङ्गे नपुंसकलिङ्गे च एषः तडागः कमलैः शोभते तडागशब्दः अपि पुल्लिङ्गे नपुंसकलिङ्गे च पद्माकरस्तडागोऽस्त्री अस्त्री इति अत्रापि उक्तमस्ति अमरकोशे तटः अतः तडागशब्दः पुल्लिङ्गे नपुंसकलिङ्गे च अपघातकारणतः तस्य पादे व्रणः जातः व्रणशब्दः अपि पुंसि नपुंसके च व्रणः अस्त्रियाम् इति अमरे उक्तमस्ति अतः व्रणशब्दः पुल्लिङ्गे नपुंसकलिङ्गे च नदीतीरे क्रीडता बालेन पङ्कः स्पृष्टः पङ्कशब्दः अपि पुल्लिङ्गे नपुंसकलिङ्गे च अस्त्रीपङ्कं पुमान् पाप्मा इति प्रसिद्धः अमरकोश प्रसिद्धा पङ्क्तिः अमरकोशस्य अस्त्री इति उक्तम् अतः पङ्कशब्दः पुल्लिङ्गे नपुंसकलिङ्गे च मुनिना कमण्डलुः स्पृष्टः कमण्डलुशब्दः अपि पुल्लिङ्गे नपुंसकलिङ्गे च कोशप्रामाण्यं कमण्डलुः स्यात् करके न स्त्रीणा प्लक्षपादपे इति पुल्लिङ्गे नपुंसकलिङ्गे च अन्ये केचन उभयलिङ्गकाः व्यावहारिकाः शब्दाः एते प्रायः अस्माभिः प्रतिदिनं व्यवहारे एते शब्दाः प्रयुज्यन्ते तादृशाः शब्दाः अत्र दत्ताः उभयलिङ्गकाः शब्दाः पार्श्वः पार्श्वं तस्य अमरकोशप्रयोगः पार्श्वमस्त्री कण्टकः कण्टकं कण्टको न स्त्रियाम् इति मेदिनीकोशः मोदकः मोदकं मोदकः खाद्यभेदोऽस्त्री अस्त्री इति उक्तं मोदकः मोदकं मण्डः मण्डं मण्डोऽस्त्री सारपिच्छयोः इति तिलकं तिलकः इति द्वयमपि उभयथा अपि
तमालपत्र तिलक चित्रकाणि विशेषकम् द्वितीयं तुरीयं च न स्त्रियाम् इति अमरकोशे उक्तम्। तिलकशब्दः लिङ्गद्वयेपि। किरीटं किरीटः, किरीटं पुन्नपुंसकम् इति अमरकोशः। तथैव फलकः फलकम्, फलको स्त्री। पीठः पीठं, पीठमस्त्रियाम् इति त्रिकाण्डकोशः। सौधः सौधम्, सौधो स्त्री राजसदनम्। सौधः इत्यस्य राजसदनम् इति अर्थः, अस्त्री इति उक्तम्। खलीनः खलीनम्, कविका तु खलीनोस्त्री। पुच्छः पुच्छम्, तारका तारकम्। पुच्छोस्त्री लूमलाङ्गूले, पुच्छशब्दः उभयलिङ्गः। तारका तारकम्, नक्षत्रे चाक्षिमध्ये च तारकं तारकापि च इति। वलयः वलयम्, वलयः कण्ठरोगे स्यात्। नाकङ्कणे पुंनपुंसकम् इति वलयशब्दः अपि उभयलिङ्गकः। तथैव शूर्पशब्दः, सः अपि उभयलिङ्गकः। शूर्पः शूर्पम्, प्रस्फोटनं शूर्पमस्त्रि इति प्रसिद्धा अमरकोशपङ्क्तिः। अङ्गारः अङ्गारम्, अथ न स्त्री स्यात् अङ्गारः इति। गोमयः गोमयं, गोविट् गोमयमस्त्रियाम्, तत्रापि अस्त्रियाम् इत्युक्तम्। नूपुरः नूपुरम्, पादाङ्गतं तुलाकोटिर्मञ्जीरो नूपुरोस्त्रियाम् इति अमरकोशः। लोहः लोहम्, मणिः मणिः पुंनपुंसकमिति न, अत्र पुल्लिङ्गे स्त्रीलिङ्गे च। मणिस्त्रीपुंसयोरश्मजातौ इति मेदिनीकोशः। क्रकचः क्रकचं, क्रकचः करपत्रे स्त्री इति। प्रयोगः दर्शितः। अन्यः अपि कश्चन विशेषः अस्ति वृक्षफलविषये। वृक्षशब्दः पुंलिङ्गे पुल्लिङ्गे, फलं नपुंसके। यथा उदाहरणार्थं गृहिण्या दश आम्राः क्रीताः, कृषिकेण दश आम्राः आरोपिताः। अत्र वाक्यद्वयमस्ति, वाक्यद्वये अपि आम्रशब्दः पुल्लिङ्गे प्रयुक्तः। प्रथमे वाक्ये सः फलवाचकः, दश आम्रफलानि क्रीतानि गृहिण्या इति अर्थः। द्वितीये वाक्ये वृक्षवाचकः, आम्रवृक्षाः आरोपिताः इति। फलवाचकः यदा भवति तदा सः पुंसकलिङ्गे प्रयोक्तव्यः। फलवाचके पुल्लिङ्गप्रयोगः दोषाय, अतः प्रथमं वाक्यम् अशुद्धम्। एकः एव शब्दः संस्कृतभाषायां फलं वृक्षं च वदति, यथा आम्रः इति शब्दः। वृक्षवाचकत्वे तस्य पुल्लिङ्गता, फलवाचकत्वे च नपुंसकलिङ्गता। अतः आम्रवृक्षः इति वक्तव्यं नास्ति, आम्रः इत्येतावता अलम्। अतः प्रथमवाक्यं गृहिण्या दश आम्राणि क्रीतानि इति वक्तव्यम्। अत्र काचित् प्रक्रिया दर्शिता अस्ति, फले लुको इति सूत्रेण तस्य लोपः भवति इति प्रक्रिया अत्र दर्शिता अस्ति। अतः आम्रः इत्युक्ते आम्रवृक्षः, आम्रम् इत्युक्ते आम्रफलम्। एतादृशशब्दानामेव अन्यानि उदाहरणानि पश्यामः। पनसः इति वृक्षः पनसम् इति फलम्। आमलकः इति वृक्षः आमलकं प्रसिद्धम्। जम्बीरः इति वृक्षः जम्बीरं फलम्। पूगः वृक्षः पूगम्।
नारिकेलः नारिकेलं नारंगः वृक्षः नारंगं फलं दाडिमः वृक्षः दाडिमं फलं खर्जूरः वृक्षः खर्जूरं फलं वृन्ताकः वृक्षः वृन्ताकं फलं सर्वे फलवाचकाः नपुंसके इत्यपि नियमः नास्ति यथा द्राक्षा भल्लातकी एते शब्दाः स्त्रीलिंगे भवन्ति कलाय शब्दः पुल्लिंगे अस्ति एवं सर्वत्रापि अनुभवेनैव लिंगभेदः ज्ञातव्यः एतावत्पर्यन्तं पदानां लिङ्गविषये वयं ज्ञातवन्तः नियतलिङ्गाः इति विषयः व्याधि इत्यादीनां शब्दानां विषये उभयलिङ्गः इति शब्दविषये तथैव वृक्षशब्दविषये फलशब्दः नाम वृक्षार्थकशब्दानां विषये फलार्थकशब्दानां विषये वयं ज्ञातवन्तः इतः परम् अवशिष्टाः ये विषयाः तेषां विषये ये विशेष अंशाः भवन्ति लिङ्गविषये तादृशानि कतिचन उदाहरणानि पश्यामः एतावत्पर्यन्तं ये विषयाः उक्ताः तेषां विषये केऽपि प्रश्नाः सन्ति चेत् कृपया हस्तम् उत्तोलयन्तु प्रश्नाः न सन्ति चेत् अग्रे गन्तुं शक्नुमः कविता महोदय हरि ओम् वृन्ताकः इत्युक्ते आङ्ग्लभाषायां किम् उक्तवन्तः आङ्ग्लभाषायां ब्रिञ्जाल् इति वदन्ति अनन्तरम् अनन्तरम् एक प्रश्नम् अस्ति अर्गला अर्गला इत्युक्ते यत्र द्वारस्य पिधानं क्रियते तत्र यत् साधनं भवति तस्य अर्गला इति नाम अहं न स्पष्टं यत्र गृहस्य द्वारं भवति गृहस्य द्वारं पिधानार्थं यत् साधनं भवति धन्यवादः धन्यवादः मालकोण्डय्य महोदय हरि ओम् हरि ओम् महोदय भवान् बहुवारम् अमरकोशे किम् अस्ति इति उक्तवान् सत्यं किन्तु तत् वाक्यानि वा पदानि वा ज्ञातुं कष्टं भवति किमर्थं चेत् अमरकोशे कथं लिखितवान् इति श्लोकः त्रयः चत्वारि पञ्च सूत्रेषु अमरसिंहमहोदय सम्यक् लिखितवान् ताः ते सूत्राः सम्यक् न जानाति चेत् तत् पदानि वा वाक्यानि वा अमरकोशे भवान् उक्तवान् खलु ज्ञातुं कष्टं भवति तत्कारणे मम प्रार्थना अस्ति त्रयः श्लोकेषु सम्यक् पाठयतु इति अस्तु प्रयत्नं कुर्मः इदानीम् अस्माकम् अवधानं तु अत्र ये प्रयुक्ताः शब्दाः सन्ति तेषां विषये अस्माकम् अवधानं तेषां लिङ्गविषये एव अवधानं तथा अग्रे अभ्यासेनैव अग्रिमकक्षासु एतं विषयं वयं स्वीकुर्मः अस्तु महोदय पार्वती महोदय पार्वती महोदयायाः प्रश्नः अस्ति
पार्वती महोदयायाः कोऽपि प्रश्नः अस्ति वा अस्तु महादेवन महोदय महोदय उभयलिंग पदाः अमरकोशे अस्त्री इति निर्दिष्टाः अस्त्री इत्युक्ते पुंसि नपुंसके इति अवगन्तव्यं सः अर्जलामपसारिद्वारस्य पाकम् उद्घाटितवान् इति उदाहरणे अमरकोशः वदति तत् तद्विष्टम्भोर्जलं न अस्ति इति न उक्तं तत्र तद्विष्टम्भोर्जलं न इत्युक्ते तत्र न इत्यस्य नपुंसकम् इत्यर्थः सत्यम् अतः नपुंसकेऽपि अस्ति इति उभयता इति अवगन्तव्यम् द्राक्षा इति विषये तु द्राक्षाफलम् इत्येव द्राक्षावृक्षः इत्येव तत्र पुनः नपुंसकलिङ्गम् इति नास्ति द्राक्षा इति फलं तत् स्त्रीलिङ्गपदं वृक्षः अपि द्राक्षावृक्षः इत्येव तत्र नपुंसकलिङ्गं न भवति बृन्दामहोदयायाः प्रश्नः आसीत् द्राक्षा इति विषये द्राक्षाफलम् इति स्त्रीलिङ्गे एव द्राक्षम् इत्यादिकं नास्ति वृक्षः अपि द्राक्षावृक्षः इत्येव रामकृष्णमहोदय रामकृष्णमहोदयस्य प्रश्नः अस्ति वा हरिः ओम् श्रूयते वा श्रूयते सर्वा संस्कृतभाषायां सर्वाणि पदानि शुद्धम् अशुद्धं पट्टि अस्ति वा अस्ति चेत् कृपया दर्शयतु सर्वेषां पदानां तथा पट्टिका कुत्रापि नास्ति अस्मिन् पुस्तके शुद्धिकौमुदी इति अस्मिन् पुस्तके ये व्यावहारिकाः शब्दाः अस्माभिः प्रतिदिनं प्रयुज्यन्ते तेषु केचन शब्दाः ये प्रतिदिनम् अस्माकं श्रवणपथे सन्ति ते केचन अत्र सङ्गृहीताः सन्ति अस्मिन् पुस्तके एते एतावन्तः एव शब्दाः इति तु संस्कृतवाङ्मये तथा कोऽपि नियमः इति नास्ति यत्र प्रतिदिनं प्रयोगः अस्ति तं प्रयोगम् आधारीकृत्य कानिचन पदानि एव अत्र सङ्गृहीतानि सन्ति धन्यवादः रोहिणी महोदय नमो नमः I'm sorry, you'll have to forgive me, I don't speak Sanskrit so well, but my question has been addressed a little bit, but not completely. When you say Ubhaya in gender, we're talking only about masculine and neuter. Are there any words which are feminine and neuter or feminine and masculine? And is there a logic to it? Ubhaya iti vishaye, pullingam, strilingam, napunsakalingam iti kopi bhedaha iti nasti. Ubhayam nama dvayam itteva arthaha. यत् पुल्लिङ्गं नपुंसकलिङ्गम् अथवा पुल्लिङ्गं स्त्रीलिङ्गम् अथवा स्त्रीलिङ्गं पुल्लिङ्गम् इति उभयशब्दः तस्मिन् अर्थे अस्ति टु इत्यर्थे एव अतः अत्र यानि उदाहरणानि दर्शितानि प्रायः सर्वमपि पुल्लिङ्गं नपुंसकलिङ्गम् आसीत् किन्तु उभय इत्यस्य द्वयम् इत्यर्थः एतदेव इति अर्थः कोऽपि नास्ति अत्र यथा मणिशब्दः आसीत् मणिशब्दः अपि उभयलिङ्गः किन्तु पुल्लिङ्गं स्त्रीलिङ्गं च तत्र अतः उभय इत्यस्य द्वयम् इत्येव अर्थः एतदेव लिङ्गम् इति तथा नियमः नास्ति धन्यवादः
हाँ सत्यम मैं पूर्व द्राक्षा वृक्ष द्राक्षा तो वृक्ष न बोति द्राक्षा लता एव अतः द्राक्षा लता इत्येव प्रयोगः द्राक्षा फलम् इत्येव प्रयोगः धन्यवादः शारदा महोदय शारदा महोदयायाः प्रश्नः अस्ति वा नमस्ते महोदय नमस्ते मम संशयः प्रश्नः प्रश्नम् प्रश्नः इत्येव प्रश्नः इत्येव मन्त्रः प्रश्नः इत्यत्रापि तस्य द्वितीयविभक्तौ प्रश्नं पृच्छतु इत्येव सः द्वितीयविभक्ति प्रथमाविभक्तौ तु पुल्लिङ्गमेव मन्त्रशब्दः नपुंसकलिङ्गे अस्ति मन्त्रशब्दः अपि पुल्लिङ्गे अस्ति मन्त्रः इत्येव सूत्रं नपुंसकलिङ्गे धन्यवादः सुंदर रामन महोदय वृन्ताकः अर्थः कः वृन्ताकः वृन्ताकम् वृन्ताकः इत्यस्य वृन्ताकः ब्रिंजाल इति आंग्लभाषया प्रयुज्यते बल्ला बल्लाकी बल्लातकी बल्लातकी द्राक्षा बल्लातकी बल्लातिकी इत्युक्ते क्याश्यूनट् क्याश्यूनट् ओ धन्यवादः द्राक्षा तु प्रसिद्धा एव प्रसिद्ध विद्यानन्दसरस्वती महोदय हरि ओम् एकः प्रश्नः जम्बीरः इति आङ्ग्लभाषया कः अर्थः जम्बीरः इत्यस्य लेमन् इति आङ्ग्लभाषया वदन्ति धन्यवादः मीना महोदय मीना महोदयायाः प्रश्नः अस्ति वा श्रूयते वा श्रूयते द्राक्षा फलं नपुंसकलिङ्गमेव द्राक्षा वृक्षः द्राक्षा एव फेमिनिन् द्राक्षा इति शब्दः एव स्त्रीलिङ्गे अस्ति द्राक्षाफलम् इत्येव यदि समस्तं वदति द्राक्षाफलम् इति नपुंसकलिङ्गं केवलं द्राक्षा चेत् स्त्रीलिङ्गे एव द्राक्षा इत्येव द्राक्षः द्राक्षम् इति सर्वं नास्ति लता चेदपि द्राक्षा लता इत्येव यदि फलमिति योजयति तदा नपुंसकलिङ्गं भवति द्राक्षाफलम् इति नो चेत् स्त्रीलिङ्गे खर्जूर इति डेट्स् इति यदुच्यते तत् खर्जूर इति मुत्तुलक्ष्मी महोदयायाः प्रश्नः अस्ति वा मुत्तुलक्ष्मी महोदया प्रश्नः अस्ति चेत् कृपया पृच्छतु भवत्याः ध्वनिः न श्रूयते भवत्याः ध्वनिः श्रूयमाणा नास्ति प्रायः सर्वेषां प्रश्नाः स्वीकृताः इति चिन्तयामि इतः अवशिष्टः विषयः शेषः इति उक्तात् अन्यः
शेषः लिङ्गविषये पूर्वं ये अंशाः उक्ताः तेभ्यः अन्येषामपि केषाञ्चन शब्दानां विषये अस्माभिः अवधातव्यं भवति ते केचन विशिष्टाः शब्दाः अत्र स्वीकृताः जलेन सिक्तेभ्यः बीजेभ्यः अङ्कुराणि उत्पद्यन्ते अङ्कुराणि इति दोषाय अङ्कुराः इति पुंसि प्रयोक्तव्यम् अङ्कुरो अभिनवोद्भिधि इति अमरकोशः अङ्कुरः इत्येव अमरकोशे उक्तमस्ति अतः अङ्कुरः इति पुल्लिङ्गे एव बहुवचनम् अङ्कुराः इति द्वितीयम् उदाहरणं यथा बीजः भवति बीजः तथा खलु भवति अङ्कुरः अत्र बीजशब्दः नपुंसके अतः बीजम् इत्येव वक्तव्यम् अमरकोशे उक्तं हेतुर्ना कारणं बीजम् इति नपुंसकलिङ्गे प्रयुक्तमस्ति अतः बीजम् इत्येव प्रयोक्तव्यं पुल्लिङ्गे न एतत् नगरं धनिनाम् आकरम् अस्ति आकरः अस्ति इति पुंसि प्रयोक्तव्यम् आकरशब्दः पुल्लिङ्गे एव अयं पण्डितः ज्ञानानाम् आगारः अस्ति अत्र आगारम् इति नपुंसके प्रयोक्तव्यम् आगारशब्दः नपुंसके भवनागारमन्दिरम् इति प्रयोगः अमरकोशे अस्ति कारागारः प्रसिद्धः एव तत्रापि बहुधा प्रयोगः अस्माभिः क्रियते कारागारः इति कारागारम् इति प्रयोक्तव्यम् कारागारम् एव श्रीकृष्णस्य जन्मस्थानम् आसीत् आगारशब्दः नपुंसके इति पूर्वम् उक्तमेव अन्यः अपि आगारशब्दस्य प्रयोगः कार्यागार इति प्रसिद्धं पदं पाठ्यपुस्तकविषये श्वः कार्यागारः भविष्यति इति तत्रापि कार्यागारम् इत्येव प्रयोक्तव्यं कार्यस्य आगारं कार्यागारं समासे उत्तरपदम् आगारं नपुंसके न तु पुंसि अतः कार्यागारम् इत्येव प्रयोक्तव्यम् भण्डारशब्दः अस्माभिः बहुधा भण्डारः इति अत्रत्यः पुस्तकभण्डारः अत्युत्तमः अस्ति इति भण्डारः इति अपशब्दः पुस्तकभाण्डारम् इति प्रयोक्तव्यम् अथवा पुस्तकभाण्डागारं भाण्डारम् इति वा भाण्डागारम् इति वा प्रयोक्तव्यम् भण्डारशब्दः संस्कृते नास्ति अपेक्षितस्य अर्थस्य वाचकः भाण्डारशब्दः अस्ति भण्डार इति संस्कृते शब्दः नास्ति भाण्डारशब्दः नपुंसके तस्मिन्नेव अर्थे भाण्डागारम् इति शब्दः अस्ति सः अपि नपुंसके एव अग्रिमं पदं पश्यामः संस्कृतस्य महिमा केन वा वर्णयितुं शक्या इति बहुधा प्रयुज्यते महिमशब्दः नकारान्तः पुल्लिङ्गः न तु स्त्रीलिङ्गः अतः महिमा वर्णयितुं शक्यः इति प्रयोगः करणीयः आकारान्तभ्रान्त्या केचन महिमा इति आकारान्तमस्ति इति स्त्रीलिङ्गः इति स्त्रीलिङ्गम् इति भ्रमः भवति अतः तथा चिन्तनं भवति अतः महिमशब्दः नकारान्तः महिमन् इति महिमन् शब्दः नकारान्तः पुल्लिङ्गः अतः केन वा वर्णयितुं शक्यः इत्येव प्रयोक्तव्यं नगरस्य अन्तिमे सीम्नि कश्चन सन्यासी वसति स्म अत्र अन्तिमे सीम्नि इति प्रयोगः दोषाय अन्तिमायां सीम्नि इति प्रयोक्तव्यम्
यतः सीमन शब्दः नकारान्तः सः स्त्रीलिङ्गः सीमा शब्दः आकारान्तः अपि अस्ति अन्यः शब्दः सः अपि स्त्रीलिङ्गः एव सीमा सीमे स्त्रियामुभे इति अमरकोशः अतः सीमन इति नकारान्तः पुल्लिङ्गे आकारान्तः स्त्रियामिति भ्रमः मास्तु उभौ अपि स्त्रियामेव अतः अन्तिमायां सीम्नि इत्येव प्रयोगः करणीयः बालिकास्तात् पतितं दर्पणं भग्नं दर्पणः भग्नः इति पुंसि प्रयोक्तव्यम् यतः दर्पणशब्दः पुल्लिङ्गे अस्ति दर्पणः मुकुरः प्रोक्तः इति अमरमालायां लोचनाभ्यां विहीनस्य दर्पणः किं करिष्यति इति प्रसिद्धं वाक्यं हितोपदेशस्य दर्पणः इत्येव प्रयोगः धर्मसेनः इति कश्चन आसीत् पूर्वं तस्य कश्चन प्रयोगः किं तद्दर्पणमस्ति यत्र सकलम् इति तेन प्रयोगः कृतः तस्मिन् प्रयोगे दर्पणशब्दः पुंसकलिङ्गे तेन प्रयुक्तः किन्तु एतस्य तादृशं प्रमाणं किमपि नास्ति अतः दर्पणशब्दस्य पुंसि प्रयोगः एव शिष्टसम्मतः पुल्लिङ्गे एव दर्पणशब्दः प्रयोक्तव्यः बुद्धिर्यस्य बलं तस्य इति आभाणकम् एकं श्रूयते अस्मिन् वाक्ये आभाणकम् इति अशुद्धम् आभाणकशब्दः पुल्लिङ्गे आभाणकः एकः श्रूयते इति प्रयोक्तव्यम् येषु कोशेषु आभाणकशब्दः दर्शितः तत्र सर्वत्रापि पुल्लिङ्गे एव प्रयोगः दर्शितः नपुंसकलिङ्गप्रयोगः कुत्रापि न दर्शितः अतः आभाणकः एकः इत्येव वक्तव्यम् प्रथमस्थानं प्राप्तवते बहुमानं प्रदत्तम् इति प्रादेशिकभाषाप्रभावतः बहुधा प्रयुज्यते बहुमानः प्रदत्तः इत्येव वक्तव्यं बहुमानशब्दः पुल्लिङ्गे सम्मानः अधिकगौरवम् इत्यादयः यथा अर्थाः सन्ति तथैव पारितोषिकम् इत्यपि अस्य अर्थः अस्ति अतः बहुमानः प्रदत्तः इत्येव वक्तव्यम् धेनुः किसलयान् खादति इति कदाचित् प्रयुज्यते किसलयान् इति दोषः किसलयानि इति नपुंसके प्रयोक्तव्यं किसलयशब्दः नपुंसके पल्लवोस्त्री किसलयम् इति नपुंसकलिङ्गे प्रयोगः अस्ति अतः किसलयानि खादति इति प्रयोगः कालिदासः कविरत्नः अस्ति इति प्रायः प्रादेशिकभाषासु बहुधा प्रभावकारणतः संस्कृतेपि एवं प्रयुज्येत कविरत्नम् इति प्रयोक्तव्यं कविः रत्नम् इव इति उपमितसमासः प्राचीना काचिदुक्तिरस्ति जातौ जातौ यदुत्कृष्टं तद् रत्नम् अभिधीयते इति रत्नं स्वजातिश्रेष्ठे स्यात्मणौ इति कोशः रत्नशब्दः सर्वैः ज्ञातः अत्यन्तं प्रसिद्धः एव रत्नशब्दः नपुंसकलिङ्गे अस्ति उपमितसमासे उत्तरपदस्य प्राधान्यम् अयं समासस्य विषयः रत्नशब्दः नपुंसकलिङ्गे अस्ति इत्यतः यदा समासे समस्तपदमपि नपुंसकलिङ्गे एव भवति अतः कविरत्नम् इत्येव प्रयोक्तव्यम् अहोरात्रं दिनम् इति उच्यते अहोरात्रः इति प्रयोक्तव्यम् अहोरात्रशब्दः पुल्लिङ्गे अहश्च रात्रिश्च अनयोस्तमाहारः अहोरात्रः सूत्रमस्ति पाणिनीयं रात्रान्नाहाः पुंसि इति अहोरात्रं पठति इत्यत्र तु तत्र क्रियाविशेषणं भवति अतः तत्र हर्षप्रयोगः नो चेत् तु अहोरात्रः इत्येव प्रयोक्तव्यम्
संतानं नास्ति इत्यतः तेन महान् खेदः प्राप्तः। संतानः इति पुंसि प्रयोक्तव्यं। संतान शब्दः पुंसि। वंशो अन्ववायस्संतानः इति संतान शब्दः पुल्लिंगे। कार्यक्रमस्य आयोजकैः चतुष्पथः सम्यक् अलंकृतः। चतुष्पथः अलंकृतः इति दोषाय। चतुष्पथं अलंकृतम् इति प्रयोक्तव्यम्। यद्यपि पथिं शब्दः पुल्लिंगे, पथ इति चतुष्पथ इत्यत्र पथिं शब्दः पुल्लिंगे, तथापि चतुष्पथ शब्दः नपुंसकलिंगे, अतः चतुष्पथं अलंकृतम् इत्येव प्रयोक्तव्यम्। तपसि निरतस्य मुनेः पुरतः अप्सराः गोचरा जाता इति गोचरा इति भ्रमेण प्रयुज्यते। गोचर शब्दः पुल्लिंगे। गोचर संचर इति सूत्रेण तत्र गोचर शब्दः उक्तः, किन्तु सः गोचर शब्दः पुल्लिंगे एव इत्यतः अप्सराः मुनेः दृष्टेः गोचरः इति प्रयोक्तव्यम्, अथवा दृष्टेः गोचरतां गता इति वा प्रयोगः करणीयः। सुखहेतूनि भोगसाधनानि कोप न इच्छेत्। अत्र सुखहेतून् इति प्रयोक्तव्यम्। हेतुशब्दः पुल्लिंगे अस्ति इति पूर्वं प्रायः अस्माभिः पठितमस्ति। सुखहेतुः इत्यत्र समासः षष्ठी तत्पुरुषसमासः भवति। यथा पूर्वं समासविषये उक्तम्, उत्तरपदस्य यद्लिङ्गं तत्पुरुषसमासः इत्यतः अत्र तदेव लिङ्गं समस्तपदस्य। हेतुशब्दः पुल्लिङ्गे अस्ति, अतः सुखहेतून् इत्येव प्रयोगः करणीयः। सुखहेतून् भोगसाधनानि, कदाचित् कथने एवं क्लेशः चेत् सुखहेतुभूतानि इति प्रयोगः कर्तुं शक्यते। एवमेव यदि पापः क्रियते तर्हि नरकं प्राप्यते। तत्र नरकशब्दः नरकम् इति प्रयोगः दोषाय, पापशब्दस्य पुंसि प्रयोगः अपि दोषाय। नरकः इति पुंसि, नरकशब्दः पुल्लिङ्गे एव। स्यान्नारकस्तु नरको निरयो इति अमरकोशः। पापशब्दः नपुंसके, पापं किल्बिषकल्मषम् इति। इतोपि केचन कानिचन उदाहरणानि सन्ति, किन्तु समयः अतीतः इति कारणेन अत्र एतां कक्षां स्थगयामः। अग्रिमकक्षायाम् अन्यानि उदाहरणानि, लिङ्गविषये अन्ये विषयाः च अस्माभिः द्रष्टुं शक्याः। एतावता उक्तस्य विषये केऽपि सन्देहाः सन्ति चेत् कृपया हस्तम् उत्तोलयन्तु, अन्यथा कक्षाम् इदानीं समापयामः। आम् महोदय, समीचीनं। पाठ्यक्रमस्य विषयः कुत्र स्थापितः, कुत्र लभ्यन्ते महोदय, प्रेषयित्वा इदानीं यद् दर्श्यते तद्वा? आम् तदेव। एते विषयाः सर्वेपि अत्र अस्मिन् जालपुटे द्रष्टुं शक्यन्ते सर्वेपि। इदानीं यत् पुरतः दृश्यते खलु, अस्मिन् जालपुटे सर्वेपि पाठाः द्रष्टुं शक्यन्ते। धन्यवादः। पाठितस्य विषये केऽपि सन्देहाः सन्ति चेत् अत्र पत्रमपि प्रेषयितुं शक्यते। अन्यान् विषयान् अग्रिमकक्षायां पश्यामः।
सर्वेभ्यः धन्यवादाः।